द्वितीयोऽध्यायः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे। ऋषिरुवाच ॐ देवासुरबुभूत्युद्धं पूर्णमब्धशतं पुरा महिषे असुराणामधिपे देवानाञ्च पुरन्दरे। ॐ तत्रासुरैर्महावीर्यैः देवसैन्यं पराजितं जित्वा च सकलान् देवानिन्द्रो भून्महिषासुरः। ॐ ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ। ॐ यथा वृत्तं तयोस्तद्वन्महिषासुरचेष्टितं त्रिदशाः कथयामासुर्देवाभिभवविस्तरम्। ॐ सूर्येन्द्राग्न्यनिलेन्दूनां यमस्य वरुणस्य च अन्येषाञ्चाधिकारान् स स्वयमेवाधितिष्ठति। ॐ स्वर्गान् निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना। ॐ एतद्वः कथितं सर्वममरार्विचेष्टितं शरणं वः प्रपन्नास्मो वधस्तस्य विचिन्त्यताम्। ऋषिरुवाच ॐ इत्थौ निशम्य देवानां वचांसि मधुसूदनः चकारकोपं शम्भुश्च भ्रुकुटीकुटिलाननौ। ॐ ततोऽतिकोपपूर्णस्य चक्रुणो वदनात्ततः निश्चक्राममहत्तेजो ब्रह्मणस्यङ्करस्य च। ॐ अन्येषाञ्चैव देवानां शक्रादीनां शरीरतः निर्गतं तु महत्तेजस्तच्चैक्यं समगच्छत। ॐ अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम्। ॐ अतुलं तत्र तत्तेजः सर्वदेवशरीरजम् एकस्थं तदभून्नारी व्याप्तलोकत्रयन्पुषा। ॐ यदभूच्छाम्भवन् तेजस्तेनाजायत तन्मुखम्। ॐ याम्येन चाभवन् केशाः। ॐ बाहवो विष्णुतेजसा। ॐ सौम्येन स्तनयोर्युग्मम्। ॐ मध्यं च इन्द्रेण चाभवतु। ॐ वारुणेन च जङ्घोरु। ॐ नितम्बस्तेजसा भुवः। ॐ ब्रह्मणस्तेजसा पादौ। ॐ तदङ्गुल्योर्कतेजसा। ॐ वसूनाञ्च कराङ्गुल्यः। ॐ कौबेरेण च नासिका। ॐ तस्यास्तु दन्ताः सम्भूताः प्राजापत्येन तेजसा। ॐ नयनत्रितयं यज्ञे तथा पावकतेजसा। ॐ भ्रुवौ च सन्ध्ययोस्तेजः। ॐ श्रवणावनिलस्य च। ॐ अन्येषाञ्चैव देवानां सम्भवस्तेजसां शिव। ॐ ततः समस्तदेवानां तेजोराशिसमुद्भवां तां विलोक्यमुदं प्रापुरमरा महिषार्दिताः। ॐ ततो देवा ददुस्तस्यै स्वानि स्वान्यायुधानि च। ॐ ऊचुर्जयजयेत्युच्चैर्जयन्तीं तेजजयिषिणः। ॐ शूलं शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकभृत्। ॐ चक्रं च दत्तवान् कृष्णः समुत्पाट्य स्वचक्रतः। ॐ शङ्खं च वरुणः। ॐ शक्तिं ददौ तस्यै हुताशनः। ॐ मारुतो दत्तवान् चापं बाणपूर्णे तथेषुधि। ॐ वज्रमिन्द्रः समुत्पाट्य कुलिशादमराधिपः। ॐ ददौ तस्यै सहस्राक्षो घण्टामैरावताद्गजात्। ॐ कालदण्डाद्यमोदण्डम्। ॐ पाशं चाम्बुपतिर्ददौ। ॐ प्रजापतिश्चाक्षमालाम्। ॐ ददौ ब्रह्माकमण्डलम्। ॐ समस्तरोमकूपेषु निजरश्मीन् दिवाकरः। ॐ कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलम्। ॐ क्षीरोदस्यामलं भारमजरे च तथाम्बरे। चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु। नूपुरौ विमलौ तद्वद्ग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्ताश्वङ्गुलीषु च। ॐ विश्वकर्मा ददौ तस्यै परशुञ्चातिनिर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम्। ॐ अम्लानपङ्कजां मालां शिरस्सुरसि चापराम् आददज्जलहस्तस्यै पङ्कजं चातिशोभनम्। ॐ हिमवान् वाहनं सिंहं रत्नानि विविधानि च। ॐ ददावशून्यं सुधया पानपात्रन्धनाधिपः। ॐ शेषश्च सर्वनागेषु महामणिविभूषितं नागहारं ददौ तस्येधत्तेजः पृथिवीमिमाम्। ॐ अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिताननादोच्चैः साट्टहासं मुहुर्मुहुः। ॐ तस्यानादेन घोरेण कृत्स्नमापूरितं नभः। ॐ अमायतातिमहता प्रसिद्धो महानभूतु। ॐ चुक्षुः-सकलालोकाः। ॐ समुद्राश्च च कम्पिरी। ॐ चचालवसुधा। ॐ चेलुः-सकलाश्च महीधराः। ॐ जयेति देवाश्च मुदा तामूचुः सिंहवाहिनीम्। ॐ तुष्टुवर्मुनयश्चैनां भक्तिनम्रात्ममूर्तयः। ॐ दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यमपरारयः सन्नद्धाखिलसैन्यास्ते समुत्तस्थोरुदायुधाः। ॐ आह किमेतदिति क्रोधादाभाश्च महिषासुरः आभ्यधावत तं शब्दमशेषैरसुरैर्वृतः। ॐ स ददर्श ततो देवीं व्याप्तलोकत्रयान्त्विषा पादाक्रान्त्या नतभुवं किरीटोल्लिखिताम्बरां क्षोभिताशेषपाताळां धनुर्ज्यानिस्वनेन तां
दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थिताम् ॐ ततः प्रववृते युद्धं तया देव्या सुरद्विषां शस्त्रास्त्रैर्बाहुधा मुक्तैरादीपितदिगन्तरम् ॐ महिषासुरसेनानीश्चक्षुराक्षो महासुरः युयुधे ॐ युयुधे चामरश्चान्यश्चतुरङ्गबलान्वितः ॐ रथानामयुधैषड्भृदग्राक्षो महासुरः ॐ अयुध्यतायुतानाञ्च सहस्रेण महाहनुः ॐ पञ्चाशद्भिश्चनुयुतैः असिलो महासुरः ॐ अयुतानां शतैषड्भिर्भास्करो युयुधेरणे ॐ गजवाजसहस्रौघैरनेकैरुग्रदर्शिनः वृतोरथानां कोट्या च युद्धे तस्मिन्न युध्यत युतः कालो रथानां च रणे पञ्चशतायुतैः युयुधे चासुरैस्तत्र तावद्भिः परिवारितः उग्रास्यश्चोग्रवीर्यश्च त्रिनेत्रश्च महाबलः कराळश्च तथा ताम्रोन्धकश्चैव महासुरः दुर्धरो दुर्मुखश्चैव युयुधे च तथोद्धतः ॐ बिडालाक्षोयुतानां च पञ्चाशद्भिरथायुधैः युयुधे संयुगे तत्र रथानां परिवारितः ॐ अन्ये च तत्रायुतशो रथनागहयैर्वृताः युयुधुः संयुगे देव्या सह तत्र महासुराः ॐ कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्राभून्महिषासुरः ॐ अथ युद्धं तमभवद्देव्या सह सुरद्विषां लोकक्षेकरं घोरं यथा स्याद्भूतसम्प्लवः ॐ तोमरैर्भिन्तिपालैश्च शक्तिभिर्मुसलैस्तथा युयुधुः संयुगे देव्या खड्गैः परशुपट्टिसैः ॐ केचिच्च चक्षुषशक्तिः ॐ केचित् पाशान् ॐ तथा परे देवीं खड्गप्रहारैस्तु तेतां हन्तुं प्रचक्रमुः ॐ सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रतिच्छेदा निजशस्त्रास्त्रवर्षिणी ॐ अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी ॐ सोऽपि क्रुद्धो धूतसटो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्विव हुताशनः ॐ निःश्वासान्मूचेयांश्च युध्यमानारणेऽम्बिका त एव सद्यः सम्भूता गणाः शतसहस्रशः ॐ युयुधुस्ते परशुभिर्भिन्दिपालासिपट्टिसैः नाशयन्तो सृगणान् देवी शक्त्युपबृंहिताः ॐ अवादयन्तपटहान् गणाः ॐ शङ्खांस्तथा परे ॐ मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ॐ ऋषिभिस्तूयमानास्तु जयं प्रार्थ्य दिवौकसाम् ॐ ततो देवी त्रिशूलेन गदया शक्तिरिष्टिभिः खड्गादिभिश्च शतशो निजघान महासुरान् ॐ पातयामास चैवान्यान् घण्टास्वनविमोहितान् ॐ असुरान् भुवपाशेन बद्धा चान्यान् कर्षयतु ॐ केचिद्विधा कृताः तीक्ष्णैः खड्गपातैः ॐ तथा परे विपोधिता निपातेन गदया भुविशेरते ॐ बेबुश्च केचिद् रुधिरं मुसलेन भृशं हताः ॐ केचित् निपतिता भूमौ भिन्नाः शूलेन वक्षसि ॐ निरन्तराश्च रौघेण कृताः केचिद्रणाजिरे सेनानुकारिणः प्राणान् मुमुचुस्त्रिदशार्दनाः ॐ केषाञ्चिद्बाहवश्छिन्नाः ॐ छिन्नग्रीवाः तथा परे ॐ शिरांसि पेतुरञ्जेषाम् ॐ अन्ये मध्ये विदारिताः ॐ विच्छिन्नजङ्घास्त्वपरे पेतुरुर्व्यां महासुराः ॐ एकबाह्वक्षिचरणाः केचिद्देव्या द्विधा कृताः ॐ छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः ॐ कबन्धा युयुधुर्देव्या गृहीतपरमायुधाः ॐ ननृतुश्चापरे तत्र युद्धे तूर्यलयाश्रिताः ॐ कबन्धाश्छिन्नशिरसः खड्गशत्रुयुष्टिपाणयः तिष्ठतिष्ठेत्यभाषन्ता देवी मन्ये महासुराः ॐ पातितैरथनागाश्वैरसुरैश्च वसुन्धरा अगम्या सा भवत्तत्र यत्राभूत् स महारणः ॐ शोणितौघा महानद्यः सद्यस्तत्र प्रशुश्रुवुः मध्ये चासुरसैन्यस्य वारणासुरभाजिनाम् ॐ क्षणेन तन्महासैन्यमसुराणां तथाम्बिका निन्ये क्षयं यथावह्निस्तृणतारुमहाचयम् ॐ स च सिंहो महानादमुच्छ्रुजन्धुतकेसरः शरीरेभ्यो मरारीणामसूनिव विचिन्वति ॐ देव्या गणैश्च तैस्तत्राकृतं युद्धं तथासुरैः यथैनां तुष्टुवुर्देवाः पुष्पवृष्टिमुचोदिवी ॐ इति श्रीमार्कण्डेयमहापुराणान्तर्गत सावर्णिकमन्वन्तरकथान्तर्गत देवी माहात्म्यान्तर्गतो महिषासुरसैन्यवधत्वेन प्रसिद्धः मूलश्लोकमन्त्रविभागे नवशतीमन्त्रमालायां द्वितीयोऽध्यायः समाप्तः। श्रीपरमेश्वरार्पणमस्तु।